रामसखः क्वापि दिने कामद भगवन् गतः भवान् विपिनम्। सूनुभिः अपि गोपानां धेनुभिः अपि संवृतः लसद्वेषः लसद्वेषः लसद्वेषः। रामसखः क्वापि दिने कामद भगवन् गतो भवान् विपिनम्। सूनुभिरपि गोपानां धेनुभिरपि संवृतो लसद्वेष। सन्दर्शयन् बलाय स्वैरं वृन्दावनश्रियं वृन्दावनश्रियं विमलां काण्डीरैः सह बालैः भाण्डीरकम् आगमः भाण्डीरकमागमो वडं क्रीडन्। सन्दर्शयन् बलाय स्वैरं वृन्दावनश्रियं विमलां काण्डीरैः सह बालैर्भाण्डीरकमागमो वडं क्रीडन्। तावद् तावकनिधन स्पृहयालुः गोपमूर्तिः अदयालुः गोपमूर्तिरदयालुः दैत्यः प्रलम्बनामा प्रलम्बबाहुं भवन्तम् आपेते भवन्तमापेते। तावत्तावकनिधनस्पृहयालुर्गोपमूर्तिरदयालु दैत्यप्रलम्बनामा प्रलम्बबाहुं भवन्तमापेदे। जानन् अपि अविजानन् इव जानन्यप्यविजानन्निव जानन् अपि अविजानन् इव तेन समं निबद्धसौहार्दः। वडनिकटे पशुभव्याबद्धं द्वन्द्वयुद्धम् आरब्धाः द्वन्द्वयुद्धमारब्धाः। जानन्यप्यविजानन्निव तेन समं निबद्धसौहार्द वडनिकटे पडुपशुभ व्याबद्धं द्वन्द्वयुद्धमारब्ध। गोपान् विभज्य तन्वन् सङ्कं बलभद्रकं भवद् कम् अपि भवत्कमपि त्वद् बलभीरुं दैत्यं त्वद्बलभीरुं दैत्यं त्वद्बलगदं त्वद्बलगदम् अन्वम् अन्यथा भगवन् अन्वमन्यथा भगवन् त्वद्बलगदमन्वमन्यथा भगवन्। गोपान् विभज्य तन्वन् सङ्गं बलभद्रकं भवत्कमपि त्वद्बलभीरुं दैत्यं त्वद्बलगदम् अन्वमन्यथा भगवन्। कल्पित विजेतृवहने समरे परयूतकं स्वदैततरं श्रीदामानम् अदत्ताः श्रीदामानमदत्ताः पराजितः भक्तदासदां प्रदयन्। कल्पितविजेतृवहने समरे परयूतकं स्वदैततरं श्रीदामानमदत्ता पराजितो भक्तदासदां प्रदयन्। एवं बहुषु विभूमन् बालेषु वहल्सु वाह्यमानेषु रामविजितः प्रलम्बः। जहार तं दूरतः भवद्भीत्या। एवं बहुषु विभूमन् बालेषु वहल्सु वाह्यमानेषु रामविजितप्रलम्भो जहारतं दूरतो भवल्भीत्या। त्वद् दूरं त्वद्धूरं गमयन्तं तं दृष्ट्वा हलिनि विहितगरिमभरे दैत्यः स्वरूपम् आगाद् यद्रूपाद् सः हि बलः अपि चकितः अभूत् बलोऽपि चकितोऽभूत्। त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनि विहितगरिमभरे दैत्यस्वरूपमागाद्यद्रूपाद् स हि बलोऽपि चकितोऽभूत्। उच्छदया दैत्यतनोः त्वन्मुखम् आलोक्य दूरतः रामः त्वन्मुखमालोक्य दूरतो रामा विगतभयः दृढमुष्ट्या वृषदुष्टं सपदि पिष्टवान् एनम्। उच्छदया दैत्यतनो त्वन्मुखमालोक्य दूरतो रामा विगतभयो दृढमुष्ट्या वृषदुष्टं सपदि पिष्टवानेनम्। हत्वा दानववीरं प्राप्तं बलम् बलमालिलिङ्किता प्रेम्णा तावन् मिलदोः युवयोः तावन्मिलदोर्युवयोः शिरसि कृता पुष्पवृष्टिः अमरगणैः हत्वा दानववीरं प्राप्तं बलमालिलिङ्गितप्रेम्णा तावन्मिलदोर्युवयोः शिरसि कृता पुष्पवृष्टिरमरगणैः। आलम्बः भुवनानां प्रालम्बं निधनम् एवम् आरचयन् निधनमेवमारचयन् कालं विहाय सद्यः लोलम्बरुजे हरे हरे क्लेशान्। आलम्बो भुवनानां प्रालम्बं निधनमेवमारजयन् कालं विहाय सद्यो लोलम्बरुजे हरे हरे क्लेशान्।